नाम आपो जलयथाचनः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमञ्जनूतकेशवे नमः नमस्ते धन्वने बाहुभ्यां नमः या दैशिष्वतमाशवं बभूवते धनुः शिवाशरव्यायातवत् जाते रुद्रशिवा तनोरघोरा पापकाशिनी तयानस्तनुवाशन्तमया गिरिशन्तापिशाकशीः यामिशङ्गिरिशन्तहस्ते बिभृश्यस्तवे शिवाङ्गिरित्रताङ्गुरुमाहिगुंसेः पुरुषं जगत् शिवेन वदसा त्वा गिरिशाच्छावतामसि यथा नः सर्वमिज्जगदयक्ष्मगं सुमना असत् वक्ता प्रथमो देव्योऽभिषगो अहिगोस्तु सर्वान् जम्भयन् सर्वास्तया असौ यस्ताम्र अर्णवदबभ्रस्व मङ्गलः एते मागं रुद्रा अभितो दिक्षुश्रुता सहस्रशो वैशाखं हेल ईमहे पदनीलग्रेव विलोहितः उदैनं गोपा अदृशन्नदृशन्नदहार्यः उदैनं विश्वाभूतानदृष्टवृणयादनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो यस्य त्वानहन्देभ्यो करन्नमः प्रमञ्चधन्वनस्तु भयरात्मयोज्यां याश्च देहस्तैषवः परादा भगवोपा अपदत्यधनस्त्वकं सहस्राक्षरदेशते हल्यानां मुखाशिवानः समना भव विद्युन्धनः कवर्धिनो विशल्यपानवागो उत अनेशन्नस्येष वा आभरस्य निषङ्गतिः याते हेतुर्मेढुष्टमहस्ते बभूवते धनुः अस्मान् नमस्ते अस्त्वाय धायानादताय धृष्णवे भाभ्यां तदे नमो बाहुभ्यां तव परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः अथ यशस्तवारेऽस्मन्निधे हितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय अग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे शेनान्ये दिशान्तपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः षष्ठिञ्जराय त्रिषेमते पार्थीनां पतये नमो नमो बभ्रजाय विव्याधने अन्नानां पतये नमो नमो हरिकेशायोपवीतने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथाभिने क्षेत्राणां पतये नमो नमः सूताय हन्याय वनानां पतये नमो नमो रोहिताय वृक्षाणां पतये नमो नमो मन्त्रिणे वाणजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्मृता योषसीनां पतये नमो चर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्सनैवेदाय धावते सत्त्वनां पतये नमः सहवानाय व्याधिनीनां पतये नमो नमः रघुभाय निषङ्गणेष्ठेनां पतये नमो नमो निषङ्गणैषुधमते तस्कराणां पतये नमो नमो वञ्जते पतेरवे परिचरायारण्याणां पतये नमो नमः स्रकादिभ्यो दिगागुंसद्भ्यो अष्टदां पतये नमो नमो विष्णेशिने गिरिधराय नमो नमः आतन्वानेभ्यः प्रकृतानेभ्यश्च नमो नमः आयुक्षभ्यो नमो नमः सभाभ्यः सभापतिभ्यश्च नमो नमो श्वेभ्यश्वभ्यश्च नमो कृत्सेभ्यो कृत्सपतिभ्यश्च नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च नमो नमो गणेभ्यश्च नमो नमो निरूपेभ्यो विश्वरूपेभ्यश्च नमो नमो महद्भ्यः चुल्लकेभ्यश्च नमो नमो रतिभ्यो रथेभ्यश्च नमो नमो रथेभ्यः रथपतिभ्यश्च नमो नमः शेनाभ्यः शेनानिभ्यश्च नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च नमो नमस्तक्षभ्यः तदकारेभ्यश्च नमो नमः कुलारेभ्यः कर्मारेभ्यश्च नमो नमः किञ्जिष्टेभ्यो निषादेभ्यश्च नमो नमः इषुभ्यो दण्डभ्यश्च नमो नमो मृगजेभ्यः स्वनेभ्यश्च नमो नमः स्वभ्यः स्वपतिभ्यश्च नमो नमः नमो भवाय रुद्राय
रुद्राय नमः शर्वाय पशुपतये नमो नीलग्रीवाय शुभगन्धाय नमः कपद्धने व्युक्तकेशाय नमः सहस्राक्षाय शतधन्वने च नमो गिरिशाय च शतुतिष्ठाय च नमो मेघष्टमाय देशमते च नमो हरस्वाय च वामनाय नमो बृहते च बर्हीयसे च नमो वृद्धाय च संवृद्धने च नमो प्रियाय नमः आसवे जाजराय च नमः शीघ्रियाय च देभ्याय च नमो ऊर्म्याय च स्तन्याय च नमः श्रोतस्याय च दीप्त्याय च नमो ज्येष्ठाय च कनिष्ठाय च बुद्धयाय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमोर्वर्याय च खल्याय च नमः श्लोक्याय च अभिषाण्याय च नमो वन्याय श्रवाय च नमः अभिषेनाय च असुरथाय च नमः शूराय च बन्धये च नमो वर्मिने च वरोधने च नमो बिल्मिने च कवचने च नमः श्रुताय च नमो दन्तभ्याय च हरण्याय च नमो दृष्टाय च प्रभुषाय च नमो दोताय च प्रहिताय च नमो निषङ्गिने च तीक्ष्णमेधाय च स्वायुधाय च सन्वनाय च नमः सत्याय च पथ्याय च नमः काट्याय च नीप्याय नमः सूत्याय च रस्याय नमो नाद्याय च वैहन्ताय नमः इंद्रियाय च तप्याय नमो वात्याय च निष्ठ्याय च नमो वास्थम्याय नमः स्तुवाय च नमो हर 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 नमः सोमाय च रुद्राय च नमः स्थाम्राय च अर्वाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रेवदाय च दूरेवदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यः हरिकेशेभ्यो नमस्काराय नमः शम्भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय सदराय नमस्तीर्थ्याय च गोल्याय नमः पार्याय च वार्याय नमः प्रतरणाय च तरणाय नमः आधार्याय च नमः षष्ठ्याय च फेन्याय नमः सकत्याय प्रध्याय च गगनहलाय च दक्षिणाय ऊर्म्याय ऊर्म्याय दर्द्रन्नीललोहिता येषां पुरुषाणाम् येषां पशूनां मा भैर्मा रोमो येषां किञ्चन या जय रुद्रशिवादनो शिवा विश्वाहा वेशी शिवा रुद्रस्य वेशीयान् रुद्राय नमते कवर्दिने क्षेत् हेतुपदे चतुष्पदे अष्टम पुष्चङ्ग्रामे स्विन्नान्तरम् यच्छञ्चयोश्चमनराय जयवतादस्यामतवरुद्रप्रणीतौ मानो महान्तमतमानोर्भगं मानोक्षन्तमतमानोक्ष पदेपतिरमोदमातरं प्रियामानसनवरुद्ररीर्षः अनसोगेतनयेमान आयुषमानोकाशमानस्वे वीरान्मानो रुद्रभामितावधेर्हविष्मन्त नमसा विधेमते अक्षादनाथदेव पुरोहिताजन शर्म यच्चद्विपरः सुतङ्गर्तसंयवानमृगन्नभेव वहतमग्रं प्रजर्तेर्द्रस्तवानन्यन्ते वन्ददाः अवस्तरामखुद्भ्यस्तनश्ममेढ्भस्तगायधनयाय मृणयामीलिष्टमशवदमशवानस्समना भव कायधनधाय कृतं वधान आदरविनाकं व्यभ्रदागहे विकृतविलोहित नमस्ते अस्तु भगवः तदमीशानो भवः परादीनामुखाकृते अधिभूम्यो तेषाकुं सहद्रयोजनमे सन्मानदन् सहद्रयोजने सन्मानदन् नीलग्रीवाचितकण्ठा सर्वाधक्षमादरादेश नीलग्रीवाचितकण्ठा रतनपुत्रावृष्टिराज वृक्षेशस्मिन्दरा नीलग्रीवा वीलोहिताहय भूतानामधिकृतयोपसकाशक्तभद्रहायन्नेषु युध्यन्तरात्रेषु भूतवतनानो ये पधाम् पदलक्षैलप्रदाय विधाय तीर्थाय प्रजन्तरुकावन्तरशङ्गिनः ये एतावन्तस्य भूयाकुन्तस्य दिशारुद्राविदस्य रे देशाकुन्ताश्रयोजनेव सन्मानः अभ्याये पृथिव्यां ये अन्तरिक्षे ये दिवेशामन्नं वादवर्षमिषोस्तेभ्यः दशदेशद्वास्तेभ्यो नमस्ते न मृडयन्ते यन्विष्मयश्च न द्वेष्टितं वदं भेददामि यजामहे तगन्धिं पुष्टिवर्धनोर्वार्गबन्धनान्मुच्चर्वक्षीयमाम रुद्राग्नयाप्सय औषधीशय रुद्रविश्वाभवनावेश तस्मै रुद्राय नमोऽस्तु मृत्यार्मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां निरदर्द्रमाविशान्तकः तेनान्नेनाप्याय रुद्राय विष्णवे मृत्युर्मे पाहि दीर्घायुष्मन्तं कुरु कुरु सदा शिवो